नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः षष्ठतमः श्लोकः अहमत्र पठामि। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। अथ श्लोकस्य पदच्छेदः। कर्मेन्द्रियाणि संयम्य यः आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः सः उच्यते। अथ श्लोकस्य अन्वयः। कर्मेन्द्रियाणि संयम्य यः मनसा इन्द्रियार्थान् स्मरनास्ते विमूढात्मा सः मिथ्याचारः उच्यते। अनन्तरं श्लोकस्य सारांशश्च। यः वाक्पाणिपादादि कर्मेन्द्रियाणि वशीकृत्य स्वमनसा इन्द्रियार्थान् विषयान् चिन्तयति विवेकशून्यः सः कपटाचारी इति कथ्यते। धन्यवादः।